वरं कर पीताम्बरं करविराजित शङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं पातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धेयतन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावत्त्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरति बहुश श्रूयते व्यासवाक्यम्। तत्सच्चत्यादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मल ब्रह्म सिन्धौ खल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्त्वदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमं शङ्खमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि समहिमविभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकला यावली केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवके दावका जीवभाजा नित्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चे जीवा कथौ वा मधुरतरमितं त्वत्वपुषिद्रसातं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां भूदिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्य हरे त्वं क्षुद्रन्तं शक्रपाटी ध्रुममभिलषति व्यर्थमथिव्रजोऽयं कारुण्यकाममन्यन् ददति खलु परे स्वात्मनस्त्वं विशेषात् ऐश्वर्यादिशतेन्ये जगति पर
वचने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः पञ्चात्मा रामये वेद्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजसंहारिवीर्यं विमलमपि यशो निःस्पृहैर्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तत्त्वारागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमादहसितोल्लासं सुनासापुटम् दण्डोद्यन्मकराभकुण्डलयुगं खण्डोज्ज्वलकौस्तुभम् भद्रोपौवनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कनोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगता शङ्कारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योदरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोपाश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्ताधृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्य भदकष्टमच्युत विभो त्वत्रूपमानोऽन्यक प्रेम स्थैर्यमयाद चापलफला चापल्यवातोऽथ भूत् लक्ष्मी सावकरामणीयकहृदैवेयं परेष्वस्थिरे यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः प्रस्तावदत्तादर एवं भूतमनोन्यता न वसुधा निष्यन्दसन्दोहनम् तद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् यत् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगत्वया कर्म ज्ञानमयादृशोतमतरो योगीश्वरै गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकाशात्मिका भक्तिर्निश्रममेव विश्वपुरुषै लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलै यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वौ व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकशक्तिरेव सततं स्वादीयसी श्रेयसी
अत्यायासकराणि कर्मपटलान् आचर्यनिर्यन्मला बोधे भक्तिपदे तवाप्युचिततामायान्ति किं तावताम् क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः सिद्धा तत्त्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः तद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसाद्रता द्रुततरम् पातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्वरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ता स्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् तदक्लिष्टं कष्टं तव चरणसेवारसवरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरुदयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्गायं गुहचन विवत्स्यामि विजने कृपासे जाता चेत् किमिव न हि लभ्यन्थनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति शस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्ना किमपरम् भवद्भक्तिस्वीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन् न खलु हृदि सन्देहकनिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैकमवचः भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमतते पादतुलसी परिघ्राणे ग्रानं श्रवणमपि ते चारुचरिते प्रबुधाधिव्याधिप्रसवचलिते मामकहृदि त्वदीयन्तद्रूपन् परमसुखचिद्रूपमुदिया उदञ्चत्रो माञ्चो गलित बहुहर्षाशु निवहः यथा विस्मव्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद कदभारं प्रशमयन् भवद्भक्तो तं संझटिति कुरु मां कंसदमन
किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयाद्भगन् तावद्देव प्रहितविविधार्थप्रलपितः पुरक्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तन् अतिनुतिनिषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति नाम तृतीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व ताभतीं कल्यते भवतुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढदादिभिर्गमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममीसुखासनं पङ्कजाद्यमपि भाववत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभिगम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्यास्महे भवतुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारये मधिशना मुहुर्मुहुः तेन भक्तिरसमन्त्रराधतामुद्भगेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुः सुचिरशीलनावशा आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरथा कृतात्मनां सान्द्रमोदसररूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्य च सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परिनिराग्रहः ऊर्ध्वलोककुतिकितु मूर्धतः सार्धमेव तरणैर्निरीयते अग्निवासरवलक्षपक्षकैरुत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ कुहरालये यथा शेषवक्त्रदगनोष्मनाद्यते ईयते भवतु पाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिर्भक्ततावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशि व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्धनं योगसिद्धिवर्धनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम्
पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायाङ्गुनसाम्यरुद्धविकृतौ तय्या गताया लयम् नो मृत्युश्च तदामृतं च समभून्नान् पुनरात्रैस्थितिः तत्रैकस्वमशिष्यथा किल परानन्दप्रकाशात्मना कालकर्म गुणाशजीवनिवह विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषानैव वदन्त्यसत्त्वमयि भो शक्त्यात्मनातिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपराधकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सकाय क्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमगमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् स विकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैः समोतिमकुलं विष्णो भवत्प्रेरणा सोऽहं च त्रिगुणक्रमा त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधिश्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्छित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणौ विभो तव भला सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनी त्वद्भला शब्दात् व्योमततः ससर्जितविभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतोत चरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनाद्याद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयत्तामसा एते भूतगणा देवा च जाता पृथक् नोषेकुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यता निघटयन् हैरण्यमण्डौ व्यधाव अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाह निर्भिन्दन्न कृता चतुर्दश जगत्रूपौ विराडाह्वयम् साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामया इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम्
एवं चतुर्दश जगन्मयताङ्गदस्य पातालमीश तव पादतलौ पतन्ति पादोद्वदेशमपि देवरसातलन्ते गुल्फत्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलञ्जगनमम्बरमङ्गनाभिः वक्षश्चक्रनिलयस्तव चक्रपाणे ग्रीवामघस्तव मुखं च जनस्तपस्तु हालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते तद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्ध छन्दांसि केशवगना सवकेशपाशाः उल्लासि चिल्लियुगलन्दृहिणस्य गेहम् पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलन् तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागणश्च दशनाशमनश्च दंश्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षि समुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते अस्त्युष्टसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदना च बाहुचारुर्युग्मचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यौ वकासुरघनोऽस्ति कुलानि वै शैलाः नाड्यः समित्समुदयस्तरवष्टरोमजीयादितौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते पातालयाधिपनमोऽस्तु निरुन्दिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलय जातोऽसि दाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं भो यो भूश्रीधरजो विकारविकसन्नानासि स्मृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसीन् वाणीमेनवशिष्टवः श्रुतिसुखां कुर्वं स्तव प्रेरणाम् कोऽसौ मामवदुत्पुमानिति जलापूर्णे जगन्मण्डले
दिक्षुद्वीक्ष किमप्यनीशितवता वाक्यार्थमुत्पश्यत दिव्यौ वर्षसहस्रमाततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भातो जगद्भ्यो बहिः शोकक्रोधविमोहसात्त्वसमुखा भावास्तु दूरङ्गता सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिष्यामावदातद्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालया भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्तर सर्वशमलौ वैकुण्ठरूपं जये नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यभिभवन् दत्ते पदन्वेहि मे अत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोडिलसत्किरीटकटकाद्या कल्पदीप्ताकृति श्रीवत्साङ्कितमात्रकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तवरूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्तः प्रसन्नाननम् राजत्कम्भुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासये दृष्ट्वा सम्भृतसम्भ्रमखमलभूत्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूप परमित्याचष्टतं त्वां भजे आतामेव शरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सद्भविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं पतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयस्य भगवन्नुल्लासयोल्लागताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनिर्वगुषो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्
प्राभ्रामकल्पजनुषाञ्च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदाप्तमधुना स्ववयोर्धरूपम् एकं परार्धमधिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्विनावतरणे च भवद्विलासान् दिनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति तज्जठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिवेशे जलैकशेषे भुवने स्वशेषे आनन्दसान्द्रानुभवस्वरूपक स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादो मया प्रसुप्तं परिषुप्तशक्तिव्रजेन तत्राखिलजीवदाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विभुद्य च त्वञ्चलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीना तेषेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु दधात दृष्टिम् तदस्वदीया दयिनाभिरन्ध्रादुदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेदम्बोरुगकुट्मलन्ते खले भरात्तोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधाम विद्वान् तमलन्यकृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सभद्मजन्माभिधिराविरासीत् स्वयाम प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन् अनुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुदादुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनमहाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निःसहायोऽख्यहम् कुतस्विदितमम्बुजं समजनीति चिन्तामगा अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चय स खलु नालरन्ध्राद्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनन्न तु कलेभरं दृष्टवान् ततः सकलनालिका विवरमार्गको मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषन्नयेकाग्रधीः समाधिबलमाधते भवदनुग्रहैकाग्रहे शतेन परिवत्सरै दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृत
सकलपद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तदृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयिङ्मणिस्फुरितमेकला सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभङ्खलतलोलसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषिदिष्ट्यादृशोः कुरुष्वधियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितः स्वगुणबं हि मा पाहि माम् लभस्व भुवनत्रयीरचनदक्षतामक्षताम् गृहानमदनुग्रहं कुरु तपश्च भूयो विदे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमाधदा मुदितचेतसौ वेधसं शतं कृततपास्ततः सकल दिव्य संवत्सरान् अवाप्य च तपोबलम् अधिबलं च पूर्वाधिकम् उदीक्ष किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भित पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवभृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिवाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितफलोत्थ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूर्हमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्धामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवानीं तावत्प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमत्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा एकादशाव्ययतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिता च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रनुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदा कृतिरुद्रसङ्कः सम्पूर्यमान भुवनत्रयभीतचेताः माता प्रजा सृजतपश्चरमङ्गलायेत्याचष्टतं कमलभू भवतीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुष्टवसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् विसृजन्नथ कर्दमञ्च वाणी विधाय विधिरङ्गजसङ्कुलो भूत्
तद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगना चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् जानन्नुपायमत देहमजो विभज्य श्रीपुंसभावमभजन्मनु तत्त्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयं स्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् एकादशं दशकं सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि देव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैषेयसकाननाद्यैः अनेकवापि मणिमन्दिरैः च अनोपमन्तं भवतो निकेतं मुनीश्वरा प्राहुरतीतकस्याः भवद्धिदृक्षोन् भवनौ विभिक्षोन् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धा तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाशयौ तौ हरिस्मृतिर्नो स्मृति नेमतुस्तान् तदेददान्याय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरासार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्य प्रसाद्य गीर्भिस्तुवतो मुनीन्द्राननन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्मानुपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावथ काश्यपाथौ सुरारिवीरामुदितौ उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धान् निजवासनाङ्गौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन् अनवाप्तवैरि भवत्प्रियां स्वां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वाम् भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहवतारवर्णनं भूम्युद्धरणवर्णनं च स्वयंभुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां
सृष्टारमापशरणं भवदङ्घ्रिसेवादुष्टाशयं मुनिजनै सगसत्यलोके कष्टं प्रजाशिषति मय्यवनिर्निमग्नास्थानं सरोजभवकल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्ते हा हा विभो जलमकन्यपि पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थन्तथङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्ताद्भूयोत कुम्भिसदृश अमजृम्भता स्वम् अभ्रे तथाविधमुदेश भवन्तमुच्चैः विस्मेरता विधिरघा सकसूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे तासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमना परिणद्य भूयः तोयाशयौ विपुलम् रतवरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवामुखघोरगोनः पूर्णप्रदीन जलदः परिघूर्णदक्षिणास्तोतृन्मुनीन् शिशिरयन् अवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलचक्रचक्रम् भ्राम्यग्निमिङ्गिलकुलम् कलुषोर्मिमालम् आविश्य भीषणरवे नरसातलस्था आकम्पयन् वसुमतीमकवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातु खानविकनय्यसुरारिखेटान्दं क्षाङ्कुरेण वसुधा अधदा सलीलम् अभ्युद्धरन्न तद्धरान् दशनाग्रलग्नमुस्ताङ्कुराङ् इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् क्रीडावराघवपुरेश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहवतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद् वरद भवदन्वेषणपरं चरन्तं सावत्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपठुतिर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णोर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन्क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरनिधरमुद्यन्तमुदका अहो आरण्योऽयं मृगहिति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसवमुद्यन्तामृधविधौ गदापानौ दैत्ये त्वमपि गृहीतो न तगदः नियुद्धेन क्रीडन् घटघटरोद्घुष्टवियता रणालोकौ सुख्यान् मिलति सुरसङ्घे धृतममुम्
निरुन्ध्या सन्ध्या तव प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिद्धव खलु गदायान्धिति भुवः गदाघाता भूमौ झटिति पतितायामहह भोः मृदस्मेरास्यस्वन्धनुजकुलनिर्मूलनचनं महाचक्रं श्रुत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये निसृजति त्वयिच्छन्धत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदतं स्वां समतनो गलन्मायो माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विदुते तथो माया चक्रे विदतगणरोषान्दमनसम् गरिष्ठाभिर्मुष्टिप्रभृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्राधपतदृशिभिः श्लाघितहृतिः तदा त्वामुद्धाम प्रथमभरद्विद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशकनचक्षुषि घृतं चतुर्होतारोऽङ्घ्रौ श्रुतपि वदने चोदरयिड गृहाजिह्वायान्ते परपुरुषकर्णे च चमसः विभो सोमो वीर्यौ वरदकलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वदेष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि पातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुकन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्भं विलसत्केलिसरोजपाणिपद्मम् असितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे त्वकर्दमाय सुवते पुलकावृताय तस्मै मनुपुत्री दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरिति नारदोपदिष्टः समगात्कर्दममागदिप्रदीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् सपनुस्वोपासनप्रभावा दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमतौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हृतकृत्वजननोत्सुकोऽन्यवात्सीत्
निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्वमजायथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश परितन्त्वं परिपाहि माङ्गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानन्नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता अमृतकृतपरुन्धे भक्तियोगस्तु सक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिदित्वं देवहूत्यै नगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिदित्वं देवहूत्यै नगादीः प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यान्तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेय कपिलतनुरिदित्वं देवहूत्यै नगादीः विमलमतिरुपातैरासनाद्यै मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिदित्वं देवहूत्यै नगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोगप्रज्ञचित्तानुवृत्तिः भवति परमभक्तिः सा किमृत्योर्विजेत्री कपिलतनुरिदित्वं देवहूत्यै नगादीः अहह भगुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः ग्रगसक्तो यातनां मय्यभक्तः कपिलतनुरिदित्वं देवहूत्यै नगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बधमुह्यत्येव तारुण्यकाले कपिलतनुरिदित्वं देवहूत्यै नगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च न निपतति काले दक्षिणाधोपगामी मयि निहितमकामं कर्म तु तत्पथार्थं कपिलतनुरिदित्वं देवहूत्यै नगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतमदिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता ममपि जनहितार्थौ वर्तसे प्रागुदीक्ष्या परम किमु बहुत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।